सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। श्रीमतः गोपालकृष्णगोखले वर्यस्य बाल्ये प्रवृत्ता घटना एषा। बालकः गोखले पठितुं शालां गच्छति स्म। शालायां गोखले वर्येण सह बहवः छात्राः पठन्ति स्म। एकस्मिन् दिने शिक्षकः विद्यार्थिभ्यः कांश्चन प्रश्नान् दत्तवान्। सर्वे विद्यार्थिनः प्रश्नानाम् उत्तराणि लिखित्वा आनीतवन्तः आसन्। तेषु गोखलेवर्यः एकः एव सर्वेषां प्रश्नानाम् उत्तराणि उत्तमरीत्या लिखितवान् आसीत्। एतेन सन्तुष्टः शिक्षकः गोखलेवर्यस्य भूरि प्रशंसां कृतवान्। गोखलेवर्याय पुरस्कारं दातुम् इष्टवान् च। शिक्षकस्य पुरस्कारदानं ज्ञात्वा गोखले रोदनं कर्तुम् आरब्धवान्। अतीव सन्तोषसमये एषः बालकः किमर्थं रोदिति इति चिन्तयन् आश्चर्यचकितः शिक्षकः गोखलेवर्यं पृष्टवान्, वत्स, किमर्थं रोदिति भवान् इति। तदा गोखलेवर्यः उक्तवान्, एतानि सर्वाणि समीचीनानि उत्तराणि मया एव लिखितानि इति भवता चिन्तितं, परन्तु एतेषु उत्तरेषु एकस्य प्रश्नस्य उत्तरं मम मित्रं पृष्ट्वा एकस्य प्रश्नस्य उत्तरं मम मित्रं पृष्ट्वा लिखितवान् अस्मि। भवन्तं वञ्चितवान् अस्मि। अतः अहं न पुरस्कारार्हः अपि तु दण्डनार्हः एव इति। एतादृशेन सत्यवचनेन शिक्षकः बहु सन्तुष्टः। सः गोखलेवर्यम् उक्तवान्, एषः पुरस्कारः इदानीं भवतः सत्यप्रियतायै दीयते। भवान् सत्यसन्धः, अतः प्रीतोऽस्मि इति।